ನಮಸ್ತೆ ಸ್ನೇಹಿತ ಭಗವಾನ್ ಗಣಪತಿಯ ಆಶೀರ್ವಾದವನ್ನು ಪಡೆಯಲು ಮತ್ತು ಕೆಲಸದಲ್ಲಿ ಬರುವ ಅಡೆತಡೆಗಳನ್ನು ತೊಡೆದು ಹಾಕಲು ಬಯಸಿದರೆ ಸಂಕಷ್ಟ ಚತುರ್ಥಿಯ ದಿನದಂದು ನೀವು ಈ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸಬೇಕು ಆ ಮಂತ್ರಗಳಾವುವು ಈ ದಿನ ಗಣೇಶ ಪೂಜೆಯನ್ನು ಭಕ್ತಿಯಿಂದ ಮಾಡಲಾಗುತ್ತದೆ ಈ ದಿನದಂದು ವಿಘ್ನಹರತನ ನಾಮಸ್ಮರಣೆ ಮಾಡಿದರೆ ಮಾತ್ರ ಭಕ್ತರ ಎಲ್ಲ ಅಡೆತಡೆಗಳು ದೂರವಾಗುತ್ತವೆ ಎಂಬುದು ಧಾರ್ಮಿಕ ನಂಬಿಕೆ ಗ್ರಂಥಗಳಲ್ಲಿ ಭಗವಾನ್ ಬ್ರಹ್ಮನು ಸಂಕಷ್ಟ ಚತುರ್ಥಿ ವ್ರತದ ಮಹತ್ವದ ಬಗ್ಗೆ ಹೇಳಿದ್ದಾನೆ ಅಂತಹ ಪರಿಸ್ಥಿತಿಯಲ್ಲಿ ಈ ಉಪವಾಸದ ಮಹತ್ವವು ಬಹಳಷ್ಟು ಹೆಚ್ಚಾಗುತ್ತದೆ ಯಾರು ಗಣಪತಿಯನ್ನು ಮನಪೂರಕವಾಗಿ ಪೂಜಿಸುತ್ತಾರೋ ಅವರ ಜೀವನದ ಎಲ್ಲ ದುಃಖಗಳು ಮತ್ತು ತೊಂದರೆಗಳು ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಜೀವನದ ಎಲ್ಲ ಅಡೆತಡೆಗಳು ದೂರವಾಗುತ್ತವೆ ಎಂದು ನಂಬಲಾಗಿದೆ ನೀವು ಸಹ ಭಗವಾನ್ ಗಣಪತಿಯ ಆಶೀರ್ವಾದವನ್ನು ಪಡೆಯಲು ಮತ್ತು ಕೆಲಸದಲ್ಲಿ ಬರುವ ಅಡೆತಡೆಗಳನ್ನು ತೊಡೆದು ಹಾಕಲು ಬಯಸಿದರೆ ಸಂಕಷ್ಟ ಚತುರ್ಥಿಯ ದಿನದಂದು ನೀವು ಈ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸಬೇಕು ಸ್ತುತಿ ಮಂತ್ರ गजाननं भूतगणादिसेवितं कपिस्थजम्बुपलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं श्रीगणेशगायत्रीमन्त्रा ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो बुद्धिप्रचोदयात् वक्रतुण्डमन्त्र सूर्यकोटि सूर्यकोटिसमर्प्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा एकदन्तं एक महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हे रम्बं प्रणाम्यहं गणेशकवच गौर्यवाच केशोति चपलो दैत्याम्ब दैत्याम्बलैपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा देवद्रुह कलह अथोस्य खंटे किञ्चित्त्वं रक्षर्थं बद्धु महर्षि मुनिरुवाच ध्यायेत्सिंहगतं विनायकमं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममं षड्बाहुकुं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखं पातु परमात्मपरात्परः अतिसुन्दरकायास्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रुयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्य स्थोष्टपल्लवौ जिहावं पातु गणक्रीडाश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थधः गणेशस्तु मुखं कण्ठं पातु देवो गणं जयः स्कन्दौ पातु गजस्कन्दः स्तनौ विघ्नविनाशनः हृदयं गणनाथास्तु एरम्भो जठरं महान् ಪಾತು ಪಾ ಪಾಶೌರ್ಯಪಷ್ಟ ವಿಘ್ನಹರ ಶುಭ ಲಿಂಗಂ ಗುಹ್ಯಂ ಸದಾ ಪಾದು ವಕ್ರ ಮಹಾಬಲ ಗಣಕ್ರೀಡೋ ಜಾನುಜಂಗೇ ಊರು ಮಂಗಳಮೂರ್ತಿಮೇಕದಂತೋ ಮಹಾಬು ಪಾದೌ ಗುಲೌ ಸದಾವತು क्षिप्रप्रसादनो बाहुपाणि आशप्रपूरकः अङ्गुलीश्च नकानाप्तु पद्म अस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत्सतनं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पुष्टतोवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणास्य मुमापुत्रो नैरुक्त्यां तु कणेश्वरः प्रतीच्यां विघ्नहर्थव्यध्वयव्यां गजकर्णकः कौबेर्यां निदीपः पायादीशान्यमीशनन्दनः दिवाव्यदेकदन्तस्तु रात्रौ सन्ध्यास्तु विघ्नरुत् राक्षसा सुरबेतालग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं ततकुलं वपुर्दनं च धान्यं च गृहान्धरांसुतांसकीन् सर्वायुधादरः तत्सद कपिलोजाविकं पातु कटोवतु। कूत्रपत्रे लिखित्वेदं यः कण्ठे धारायेत्तसिद्धिः नापयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुब्रवीत् यात्राकाले पटेद्यस्तु निर्विघ्नेन फलं लभेत् तत्काले पटेद्यस्तु विजयं चाप्नुयाद्धुर्वं मारणोश्चटनकर्षस्तम्भमोहनकर्मिणि सप्तवारं जपेदे तद्दिनामेकविंशतिः तत्तत्फलवमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पटेत्थवद्दिनानि यः कारागृहगतं सद्योराज्ञवद्यं च मोचयेत् राजदर्शनवेलयां पटेदे तत् त्रिवारतः स राजनं वंशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथमाण्डव्याय महर्षये मह्यं स कृपाय कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षानाबाधास्य भवेत्कचित् राक्षसासुरवेतालदैत्यावसम्भवा इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां षडशीतितमेऽध्याये गणेशकवचम् ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಅಂಡ್ ಕಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು